ॐ गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ अखण्डमण्डलाकारम् व्याप्तम् येन चराचरम् चरा तत्पदं दर्शितम् येन तस्मै श्रीगुरवे नमः ॐ अज्ञानातिमिरान्धस्य अज्ञाना ज्ञानाञ्जनशलाकय ज्ञाना चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः त्रैलोक्यसम्पदालेख्य समुल्लेखनभित्तये सच्चिदानन्दरूपाय शिवाय ब्रह्मणे नमः ॐ पञ्चनतनोद्भूतान् पञ्चाक्षरमनुपमान् पञ्चसूत्रकृतो वन्दे पञ्चाचार्यान् जगद्गुरून्

वैभवदायकम् सिद्धेदं सिद्धवृन्दस्य वन्दे श्रीरेणुकं गुरुम् यस्य नामामृतं पीत्वा दधीक्ष्यादि महर्षयः लेभिरे परमं धाम ले वन्दे तं दारुकं गुरुम् घोरमुखसम्भोतम् ॐ अघोरमुखसम्भोतम् अघोरचरितामृतम् एको रामशिवाचार्यम् शोकघं शरणं व्रजे ॐ तत्पुरुषमुखोद्भूतम् सत्पुरुषौघावन्दितम् स्तुत्यं श्रीपण्डिताराध्यम् संस्तवीमीप्सिताप्तये ॐ यस्य स्मरणमात्रेण नृणामुक्तिः करस्तिताः करस्तिता तं वन्दे जगदाधारम्

नमतां कामधेनवें श्रुति काम स्मृते पुराणानाम् आलयं करुणालयं नमामि भगवत्पादम् नमा शङ्करं लोकशङ्करम्